नमस्काराः, अहमस्मि राजारामशुक्लः। वाराणसीस्थ काशीहिन्दूविश्वविद्यालयस्य संस्कृतविद्याधर्मविज्ञानसङ्कायान्तर्गत वैदिकदर्शनविभागे आचार्यपदे कार्यं करोमि। अत्र ई पाठशालायां समेषाम् अत्र भवतां स्वागतम्। अद्य वयं न्यायशास्त्रस्य प्रमाणेषु श्रेष्ठतमं प्रत्यक्षप्रमाणम् अधिकृत्य किञ्चित् चर्चां कुर्मः। भवन्तः जानन्त्येव, न्यायशास्त्रं सर्वविद्यानां प्रदीपभूतं, प्रदीपस्सर्वविद्यानाम् इत्युक्तत्वात्। यतोहि न्यायशास्त्रे याः पद्धतयः आविष्कृताः, या प्रमाणमीमांसा आविष्कृता, या पदार्थमीमांसा आविष्कृता, सा अनितरसाधारणी वर्तते। तस्याः आधारेण परवर्तिदार्शनिकैः, समानकालिकैश्च दार्शनिकैः स्वीयः सर्वोपि शास्त्रार्थविचारः अग्रे नीतः। अतः न्यायशास्त्रेण परिष्कृतां पद्धतिम् आश्रित्य सर्वोपि शास्त्रीयः व्यवहारः प्रवर्तते इति कथने मनागपि संशीतिलेशः नास्ति। यदा वयं प्रमाणविषयिणीं चर्चां कुर्मः, तदा अस्माकं पुरस्तात् वस्तुचतुष्टयम् आगच्छति। प्रथमतः तेन प्रमाणेन किं ज्ञातव्यं, तदस्ति प्रमेयं। कीदृशं ज्ञानं जन्यते, तज्ज्ञानं प्रमितिः इत्युच्यते। कस्येदं ज्ञानं जन्यते, सः प्रमाता इति कथ्यते। एवं येन माध्यमेन तज्ज्ञानं जन्यते, तत् प्रमाणमिति कथ्यते। एवञ्च सर्वापि प्रमाणमीमांसा प्रमाणप्रमेयप्रमातृप्रमितिषु चतुर्षु तत्त्वेषु निर्धारिता वर्तते। अद्य वयं प्रत्यक्षविषये चर्चां कुर्मः। प्रत्यक्षेण ये विषयाः गृह्यन्ते ते प्रत्यक्षाः इत्युच्यन्ते। प्रमाणेषु प्रमाणस्य इदं वैशिष्ट्यं यत् प्रमाणस्यापि प्रत्यक्षमिति नाम, तेन प्रमाणेन जनितायाः प्रमितेः अपि प्रत्यक्षमिति नाम, तेन गृहीतानां विषयाणामपि प्रत्यक्षम् इति नाम। परन्तु तत्र व्युत्पत्तिभेदाः दृश्यन्ते। प्रत्यक्षं तावत् सर्वप्रमाणेषु श्रेष्ठमस्ति, सर्वप्रमाणानाम् उपजीव्यमस्ति। यद्यपि न्यायशास्त्रे विशिष्य नव्यन्याये अनुमानस्य प्राधान्यमस्ति, तथापि अनुमानम् अपि प्रत्यक्षाधारितं वर्तते इति कृत्वा प्रत्यक्षं सर्वप्रमाणानाम् उपजीव्यमस्ति। अनुमानं व्याप्तिज्ञानाधारितं, व्याप्तिज्ञानं प्रत्यक्षात्मकं भवति। उपमितिः सादृश्यज्ञानाधारिता, सादृश्यज्ञानं प्रत्यक्षात्मकमस्ति। शब्दबोधः शब्दज्ञानाधारिता, शब्दज्ञानञ्च प्रत्यक्षात्मकमस्ति। अतः सर्वेषां प्रमाणानां मूर्धन्यस्थानं भजते प्रत्यक्षप्रमाणं। तेन प्रत्यक्षप्रमाणेन गृहीताः विषयाः अव्यभिचारिणः यदा भवन्ति, तदा तत् प्रत्यक्षप्रमाणमिति कथ्यते। तच्च प्रमाणम् इन्द्रियम् इति वक्षते। यदा वयं प्रमेयविषयिणीं चर्चां कुर्मः, तदा प्रमेयाणां विषये अस्माभिः किञ्चित् ज्ञातव्यं। न्यायशास्त्रे प्रमेयाणां का स्थितिः? प्रमेयन्नाम प्रमायाः विषयः, ते च सर्वे पदार्थाः भवन्ति। यतोहि नैयायिकैः प्रमेयत्वम् इति केवलान्वयी धर्मः स्वीकृतः। जगति तादृशः कोऽपि पदार्थः नास्ति यः प्रमायाः विषयो न भवति। अतः नैयायिकैः प्रमेयत्वं केवलान्वयी अर्थात् जगद्वृत्तिधर्मः स्वीकृतः अस्ति।
केते प्रमेयाः पदार्थाः भवन्ति इति जिज्ञासायां नैयायिकैः काचन पदार्थमीमांसा आविष्कृता। जगति विद्यमानानां सर्वेषां वस्तूनाम् अन्तर्भावः सप्तसु पदार्थेषु कृतः वर्तते। ते पदार्थाः सन्ति द्रव्यं, गुणः, कर्म, सामान्यं, विशेषः, समवायः, अभावश्च। तेषु सप्तपदार्थेषु मध्ये द्वितीयः पदार्थः गुणः अस्ति। ते च गुणाः चतुर्विंशतिसङ्ख्याकाः नैयायिकैः वैशेषिकैश्च स्वीकृतास्सन्ति। ते सन्ति रूपं, रसः, गन्धः, स्पर्शः, सङ्ख्या, परिमाणं, पृथक्त्वं, संयोगः, विभागः, परत्वम्, अपरत्वं, गुरुत्वं, द्रवत्वं, स्नेहः, शब्दः, बुद्धिः, सुखं, दुःखम्, इच्छा, द्वेषः, प्रयत्नः, धर्मः, अधर्मः, संस्कारः चेति। चतुर्विंशतिगुणेषु केचन विशेषगुणाः, केचन सामान्यगुणाः इति विभागः कृतः अस्ति। विशेषगुणाः सन्ति रूपं, रसः, गन्धः, स्पर्शः, द्रवत्वं। तत्र द्रवत्वं नैमित्तिकसांसिद्धिकभेदेन द्विविधं वर्तते। तयोः सांसिद्धिकद्रवत्वं विशेषगुणः, नैमित्तिकद्रवत्वं तु सामान्यगुणः इति विशेषतया ज्ञातव्यम्। तदनन्तरं स्नेहः, शब्दः, बुद्धिः, सुखं, दुःखम्, इच्छा, द्वेषः, प्रयत्नः, धर्मः, अधर्मः, संस्कारः चेति। संस्कारः त्रिविधः, वेगः, भावना, स्थितिस्थापकः। तेषु भावनाख्यः संस्कारः विशेषगुणे अन्तर्भवति, अन्यौ च संस्कारौ सामान्यगुणे अन्तर्भवतः इत्यपि ज्ञेयम्। तदनन्तरं सामान्यगुणानाम् अयं विभागः। ते सामान्यगुणास्सन्ति संख्या, परिमाणं, पृथक्त्वं, संयोगः, विभागः, परत्वम्, अपरत्वं, गुरुत्वं, नैमित्तिकद्रवत्वं, संस्कारः, तत्र वेगः, स्थितिस्थापकश्च। गुणानाम् आश्रयः द्रव्यमेव भवति इति नियमः, अत एव गुणवत्त्वं द्रव्यसामान्यलक्षणम् उक्तम्। अत्र यदा वयं प्रत्यक्षप्रमाणविषये चर्चां कुर्मः, तर्हि तेन प्रत्यक्षेण या प्रमितिः जन्यते तद्विषये अवश्यं ज्ञातव्यं। यतोहि प्रमाणं नाम प्रमायाः करणं प्रमाणम् इति प्रमाणलक्षणम् उक्तम्। यावत्पर्यन्तं प्रमायाः विषये न ज्ञायते तावत्पर्यन्तं प्रमाणविषये सम्यक्तया ज्ञानं भवितुं न शक्यते। का नाम प्रमा? यथार्थानुभवः प्रमा इत्युक्तम्। अनुभवो हि बुद्धेः एकः विशेषः, बुद्धिर्नाम आत्मनः विशेषगुणः इति पूर्वमुक्तम्। बुद्धिरेव ज्ञानमित्यपि कथ्यते। ज्ञानं द्विविधं भवति, स्मृतिः, अनुभवश्च। संस्कारमात्रजन्यं ज्ञानं स्मृतिः। संस्कारेतर अजन्यत्वे सति संस्कारजन्यत्वे सति ज्ञानत्वं स्मृतेः लक्षणं भवति। इदमत्र अवश्यम् अवधातव्यं। किमपि लक्षणं लक्षणम् इति कथितुं शक्यते यदा तद् दोषरहितं भवति। लक्षणे मुख्यतः त्रयः दोषाः सम्भवन्ति, अव्याप्तिः, अतिव्याप्तिः, असम्भवश्च। लक्षान्तर्गतेष्वेव क्वचित् लक्षे यदा लक्षणं न गच्छति तदा अव्याप्तिः भवति। यथा सुगन्धवत्त्वं पृथिव्याः लक्षणम् इत्युच्यमाने सुगन्धरहिते दुर्गन्धयुक्ते घटादौ लक्षण अगमनात् अव्याप्तिः भवति। लक्षभिन्नेऽपि यदा लक्षणं गच्छति तदा अतिव्याप्तिः भवति। यथा रूपवत्त्वं पृथिव्याः लक्षणम् इत्युच्यमाने पृथ्वीभिन्ने जलादौ अपि लक्षणगमनात् अतिव्याप्तिः भविष्यति। लक्षमात्रे कुत्रापि यदा लक्षणं न गच्छति तदा असम्भवः भवति। यथा ज्ञानवत्त्वं पृथिव्याः लक्षणम्
इत्युच्यमाने पृथ्वीमात्रे कुत्रापि लक्षण अगमनात् असंभवः भवति। तथा च दोषरहितः धर्मः एव लक्षणम् इति अवगन्तव्यम्। इमानि त्रीण्यपि लक्षणानि अव्याप्तेः अतिव्याप्तेः असंभवस्य च अधोलिखितैः रेखाचित्रैः साक्षात् अवगन्तुं शक्यते। अतिव्याप्ति असंभवयोः इयान् भेदः यत् अतिव्याप्तौ अलक्षवृत्तित्वं दूषकता प्रयोजकं भवति, असंभवे तु लक्षमात्र अवृत्तित्वम्। असंभवि लक्षणं कदाचित् अलक्षेपि वर्तते यथा अत्रोदाहरणे, तथापि तन्न अतिव्याप्तेः उदाहरणं भवति। यथा अतिव्याप्तौ लक्षणस्य लक्षवृत्तित्वमपि अपेक्षितम्, अतेव अवृत्तिगगनादेः कस्यचित् लक्षणत्वे असंभवः न तु अतिव्याप्तिः अलक्षवृत्तित्वस्य तत्र विद्यमानत्वादपि। एतदेव अति इति शब्देन सूच्यते। अव्याप्तौ यत्किञ्चित् लक्ष अवृत्तित्वम् अपेक्षितम्, असंभवे तु यावत् लक्ष अवृत्तित्वम् इति तयोरपि भेदः। मध्यमपरिमाणवत्त्वं पृथिव्याः लक्षणम् अतिव्याप्तेः उदाहरणं न तु अव्याप्तेः। यद्यपि इदं लक्षणं परमाणुरूपपृथिव्यां लक्षे न गच्छति, घटादौ च गच्छति इति लक्ष एकदेशवृत्तित्वम् अतिव्याप्तिप्रयोजकम् अस्ति, तथापि अलक्षे जलादौ अपि वृत्तित्वात् इदम् अतिव्याप्तेरेव उदाहरणं भवति। एतेन इदं प्रतीयते यत् अव्याप्तिस्थले लक्षणस्य लक्ष अवृत्तित्वमेव अपेक्षितं, यथा दर्शितोदाहरणे। अतिव्याप्तिस्थले तु अलक्षवृत्तित्वेन सह लक्षवृत्तित्वमपि अपेक्षितं, निखिललक्षवृत्तित्वे तु वृत्तित्वे न निर्भरः। इदं तावत् अनेन रेखाचित्रेण ज्ञातुं शक्यते। इदानीम् अनुभवस्य निरूपणं क्रियते। स्मृतिभिन्नं ज्ञानम् अनुभवः, अर्थात् स्मृतिभिन्नत्वे सति ज्ञानत्वम् अनुभवस्य लक्षणम्। अत्र लक्षणे ज्ञानत्वमात्रकथने स्मृतेरपि ज्ञानतया अतिव्याप्तिः भवति। स्मृतिभिन्नत्वमात्रकथने तु घटादीनामपि स्मृतिभिन्नत्वेन अतिव्याप्तिः भविष्यति। स च अनुभवः चतुर्विधः, प्रत्यक्षम्, अनुमितिः, उपमितिः, शाब्दबोधश्च। एतेषां चतुर्विधानाम् अनुभवानां करणानि अपि चत्वारि भवन्ति, प्रत्यक्षम्, अनुमानम्, उपमानं, शब्दः च। उक्तञ्च न्यायसूत्रे प्रत्यक्षानुमानोपमानशब्दाः प्रमाणानीति। अद्य वयं तत्र प्रथमं प्रमाणं प्रत्यक्षम् अधिकृत्य किञ्चित् चर्चां कुर्मः। इदानीं तावत् प्रत्यक्षज्ञानस्य प्रतिपादनं कुर्मः, यतोहि प्रत्यक्षज्ञाने ज्ञाते एव तत्करणस्य प्रत्यक्षस्य प्रत्यक्षप्रमाणस्य ज्ञानं भवितुम् अर्हति। तत्र किन्नाम प्रत्यक्षज्ञानम् इति जिज्ञासायाम् उच्यते इन्द्रियजन्यं ज्ञानं प्रत्यक्षमिति। इन्द्रियजन्यत्वे सति ज्ञानत्वं प्रत्यक्षस्य लक्षणम्। इन्द्रियजन्यत्वमात्रोक्तौ इन्द्रियार्थसन्निकर्षे अतिव्याप्तिः, इन्द्रियार्थसन्निकर्षं प्रति इन्द्रियस्यापि कारणत्वात्। तद्वारणाय ज्ञानत्वनिवेशे कृते सति सन्निकर्षस्य ज्ञानरूपत्वाभावात् अतिव्याप्तेः वारणं भविष्यति। तत्र ज्ञानत्वमात्रोक्तौ अनुमित्यादौ अतिव्याप्तिः, अनुमितेरपि ज्ञानरूपत्वात्। अतः इन्द्रियजन्यत्वमपि अपेक्षितम्, अनुमितिस्तु न इन्द्रियजन्या इति अतिव्याप्तेः वारणं भवति। अत्रेयं जिज्ञासा जायते यत् ननु मनसः ज्ञानसामान्यं प्रति कारणत्वेन मनोरूप इन्द्रियजन्यत्वम् अनुमित्यादौ अपि वर्तते, अतः अतिव्याप्तिः भविष्यति इति चेत् न। इन्द्रियजन्यत्वेन इत्यत्र इन्द्रियत्वेन इन्द्रियजन्यत्वस्य विवक्षितत्वात्। तत्र हि मनसः ज्ञानसामान्यं प्रति
ಮನಸ್ತ್ವೇನ ಕಾರಣತ್ವಂ ಭವತಿ ಪ್ರತ್ಯಕ್ಷ ಮಾತ್ರಂ ಪ್ರತಿತು ಇಂದ್ರಿಯತ್ವೇನ ಇತಿ ತು ಇತಿ ನ ಅನುಮಿತ್ಯಾದೌ ಅತಿವ್ಯಾಪ್ತಿ. ಅತ್ರೇದಂ ಅವಗಂತವ್ಯಂ ಪ್ರತ್ಯಕ್ಷಂ ದ್ವಿವಿಧಂ ಬಾಹ್ಯಂ ಆಭ್ಯಂತರಂಚ. ಘಟಾದೀನಾಂ ಬಾಹ್ಯ ವಿಷಯಾಣಾಂ ಪ್ರತ್ಯಕ್ಷಂ ಬಾಹ್ಯ ಪ್ರತ್ಯಕ್ಷಮಿತಿ ಕಥ್ಯತೆ. ತಚ್ಚ ಚಕ್ಷುಃ ಶ್ರೋತ್ರ ತ್ವಕ್ ರಸನ ಘ್ರಾಣೈಃ ಪಂಚೇಂದ್ರಿಯೈಃ ಜಾಯತೆ. ಜ್ಞಾನಾದೀನಾಂ ಆಭ್ಯಂತರ ವಿಷಯಾಣಾಂ ಪ್ರತ್ಯಕ್ಷಂ ಮನೋರೂಪೇಣ ಇಂದ್ರಿಯೇಣ ಜಾಯತೆ. ದ್ವಿವಿಧಮಪಿ ಪ್ರತ್ಯಕ್ಷಂ ಆತ್ಮನಿ ಉತ್ಪದ್ಯತೆ. ಆತ್ಮನಃ ವಿಭುತ್ವೇಪಿ ಶರೀರಾವಚ್ಛೇದೇನೈವ ಜ್ಞಾನಸ್ಯ ಉತ್ಪಾದಾತ್ ತಸ್ಯ ಚ ಬಾಹ್ಯಘಟಾದಿನಾ ಸಹ ಸಾಕ್ಷಾತ್ ಸಂಬಂಧ ಸಂಭವೇನ ಮನೋದ್ವಾರಕಃ ಸಂಬಂಧಃ ವಕ್ತವ್ಯಃ. ಯತೋ ಹಿ ಮನಸಃ ಬಾಹ್ಯಘಟಾದೀನಾಂ ಸಹ ಸಂಬಂಧಃ ಕರ್ತವ್ಯಃ ತದ್ವಿನಾ ಜ್ಞಾನಂ ನ ಸಂಭವತಿ. ಮನಸಃ ಅಪಿ ನ್ಯಾಯಮತೆ ಯದ್ಯಪಿ ಅಣುತ್ವಂ ಸ್ವೀಕ್ರಿಯತೆ ತಥಾಪಿ ತಸ್ಯ ಶರೀರಾದ್ ಬಹಿರ್ಗಮನಂ ನ ಸಂಭವತೀತಿ ತಸ್ಯಾಪಿ ವಿಷೇಣ ಸಹ ಸಾಕ್ಷಾತ್ ಸಂಬಂಧ ಸಂಭವೇನ ಇಂದ್ರಿಯದ್ವಾರಕಃ ಸಂಬಂಧೋ ವಾಚ್ಯಃ. ಇಂದ್ರಿಯಂತು ವಿಷೇಣ ಸಹ ಸಂಯುಜ್ಯ ತಂ ಆತ್ಮಾನಂ ಗ್ರಾಹಯತಿ. ತತ್ರೈತತ್ ಪ್ರಕ್ರಿಯಾದ್ವಯಂ ಆತ್ಮ ಮನಸಾಯುಜ್ಯತೆ ಮನಃ ಇಂದ್ರಿಯೇಣ ಇಂದ್ರಿಯಂ ವಿಷೇಣ ಇತಿ ಸಹ ಘಟಪಟಾದಿಃ ವಿಷಯಃ ಆತ್ಮನಃ ಸ ಸಂಯುಕ್ತೋ ಭವತಿ ಮನ ಇಂದ್ರಿಯ ಉಭಯಾಭ್ಯಾಂ. ದ್ವಿತೀಯ ಆತ್ಮ ಸಾಕ್ಷಾತ್ ಮನಸಾಯುಜ್ಯತೆ ಮನಃ ಸಾಕ್ಷಾದೇವ ವಿಷೇಣ ಜ್ಞಾನಾದಿನಾ ಸಹ ಯುಜ್ಯತೆ. ತತ್ರ ಏಷಾ ಅಂತಃ ಪ್ರತ್ಯಕ್ಷ ಪ್ರಕ್ರಿಯ. ತತ್ರ ಪ್ರಥಮಸ್ಥಳೆ ಮನಸಃ ವಿಷೇಣ ಸಹ ಸಾಕ್ಷಾತ್ ಸಂಬಂಧ ಸಂಭವೇನ ನ ತತ್ ಪ್ರತ್ಯಕ್ಷಂ ಪ್ರತಿ ಕಾರಣಂ. ದ್ವಿತೀಯೇ ಯದ್ಯಪಿ ಮನಸಃ ವಿಷೇಣ ಸಹ ಸಾಕ್ಷಾತ್ ಸಂಬಂಧೋ ಭವತಿ ತಥಾಪಿ ನ ಮನಸ್ತ್ವೇನ ಇಂದ್ರಿಯತ್ವೇನೇ ಅಪಿತು ಇಂದ್ರಿಯತ್ವೇನ ಇತಿ ತತ್ರ ಸಮನ್ವಯಃ. ಜ್ಞಾನಮಾತ್ರಂ ಪ್ರತಿ ಆತ್ಮನಸ್ಸಂಯೋಗಸ್ಯ ಕಾರಣತ್ವೇನ ಅನುಮಿತ್ಯಾದೌ ಆತ್ಮನಸ್ಸಂಯೋಗಜನನದ್ವಾರ ಮನಃ ಕಾರಣಂ ನತು ಇಂದ್ರಿಯತ್ವೇನೇತಿ ನ ತತ್ರ ಅತಿವ್ಯಾಪ್ತಿಃ ಇತಿ ವಿವೇಕಃ. ಅತ್ರ ಪುನರಪಿ ಜಿಜ್ಞಾಸಾ ಜಾಯತೆ ಯತ್ ಈಶ್ವರಃ ಸರ್ವಜ್ಞಃ ನಿತ್ಯಜ್ಞಾನವಾಂಶ್ಚ. ಈಶ್ವರಜ್ಞಾನಂ ಹಿ ಪ್ರತ್ಯಕ್ಷಾತ್ಮಕಮೇವ ಭವತಿ ನತು ಅನಿಮಿತ್ಯಾದ್ಯಾತ್ಮಕಂ ಇತಿ ಈಶ್ವರ ಪ್ರತ್ಯಕ್ಷೇ ಇಂದ್ರಿಯಜನ್ಯತ್ವಸ್ಯ ವಿರಹೇಣ ಪ್ರತ್ಯಕ್ಷಲಕ್ಷಣಸ್ಯ ಅವ್ಯಾಪ್ತಿಃ ಭವತಿ. ಅಸ್ಯ ಪ್ರಶ್ನಸ್ಯ ಉತ್ತರಂ ದ್ವಿಧಾ ಪ್ರತಿಪಾದಿತಂ ವರ್ತತೆ. ಪ್ರಥಮಂ ತಾವತ್ ಅತ್ರ ಪ್ರತ್ಯಕ್ಷಸ್ಯ ಯಲ್ಲಕ್ಷಣಂ ವಿಹಿತಂ ತಸ್ಯ ಲಕ್ಷಂ ಜನ್ಯ ಪ್ರತ್ಯಕ್ಷ ಮಾತ್ರಂ ನತು ನಿತ್ಯ ಪ್ರತ್ಯಕ್ಷಮಪಿ. ಅತಃ ಈಶ್ವರ ಪ್ರತ್ಯಕ್ಷಸ್ಯ ಅಲಕ್ಷತೆಯ ತತ್ರ ಲಕ್ಷಣ ಅಗಮನೇಪಿ ನ ದೋಷಃ. ಅಸ್ಮಿನ್ ಪಕ್ಷೇ ಪ್ರಮಾಣಂತು ಮಹರ್ಷಿ ಗೌಸಮ ಪ್ರಣೀತಂ ಸೂತ್ರಮೇವ. ಇಂದ್ರಿಯಾರ್ಥ ಸನ್ನಿಕರ್ಷೋತ್ಪನ್ನಂ ಜ್ಞಾನಂ ಅವ್ಯಪದೇಶ್ಯಂ ಅವ್ಯಭಿಚಾರಿ ವ್ಯವಸಾಯಾತ್ಮಕಂ ಪ್ರತ್ಯಕ್ಷಮಿತಿ. ಅತ್ರ ಅವ್ಯಭಿಚಾರಿ ಇತ್ಯಸ್ಯ ಭ್ರಮಭಿನ್ನಂ ಇತ್ಯರ್ಥಃ ಅವ್ಯಪದೇಶ್ಯಂ ಇತ್ಯಸ್ಯ ನಿರ್ವಿಕಲ್ಪಕಂ ಇತ್ಯರ್ಥಃ ವ್ಯವಸಾಯಾತ್ಮಕಂ ಇತ್ಯಸ್ಯ ಸವಿಕಲ್ಪಕಂ ಇತ್ಯರ್ಥಃ. ತಥಾ ಚ ಭ್ರಮಭಿನ್ನತ್ವೇ ಸತಿ ಇಂದ್ರಿಯಾರ್ಥ ಸನ್ನಿಕರ್ಷ ಜನ್ಯತ್ವೇ ಸತಿ ಜ್ಞಾನತ್ವಂ ಪ್ರತ್ಯಕ್ಷಸ್ಯ ಲಕ್ಷಣಂ ಭವತಿ. ತಚ್ಚ ಪ್ರತ್ಯಕ್ಷಂ ದ್ವಿವಿಧಂ ಸವಿಕಲ್ಪಕಂ ನಿರ್ವಿಕಲ್ಪಕಂ ಚೇತಿ ಸೂತ್ರಾರ್ಥಃ. ದ್ವಿತೀಯಂ ಸಮಾಧಾನಂತು ಲಕ್ಷಣಾಂತರಾನುಸರಣಂ. ತಚ್ಚ ಲಕ್ಷಣಂ ಜ್ಞಾನಾಕರಣಕಂ ಜ್ಞಾನಂ ಪ್ರತ್ಯಕ್ಷಮಿತಿ. ಈಶ್ವರ ಪ್ರತ್ಯಕ್ಷಸ್ಯ ನಿತ್ಯತ್ವೇನ ತತ್ರ ಕಿಮಪಿ ಕರಣನ್ನ ಭವತಿ. ಜನ್ಯಪ್ರತ್ಯಕ್ಷೇ ಚ ಇಂದ್ರಿಯಂ ಕರಣಂ ಭವತಿ. ಅನುಮಿತೌ ವ್ಯಾಪ್ತಿಜ್ಞಾನಂ ಕರಣಂ ಭವತಿ. ಉಪಮಿತೌ ಸಾದೃಶ್ಯಜ್ಞಾನಂ ಕರಣಂ ಭವತಿ. ಶಾಬ್ದಬೋಧೇ ಚ ಪದಜ್ಞಾನಂ ಕರಣಂ ಭವತಿ. ಸ್ಮೃತೌ ಅನುಭವಃ ಕರಣಂ. ಏವಂ ಹಿ ಪ್ರತ್ಯಕ್ಷಾತಿರಿಕ್ತೇಷು ಸರ್ವೇಷು ಜ್ಞಾನೇಷು ಯತ್ಕಿಂಚಿತ್ ಜ್ಞಾನಮೇವ ಕರಣಂ ಭವತಿ. ತಥಾ ಚ
ज्ञानं यत्र करणं न भवति तादृशं ज्ञानमेव प्रत्यक्षम् इत्युच्यते तच्च नित्यप्रत्यक्षं जन्यप्रत्यक्षञ्च नित्यप्रत्यक्षस्य अकरणकतया जन्यप्रत्यक्षस्य च इन्द्रियकरणकत्वात् न दोषः करणलक्षणं तावत् व्यापारजनकं सत् असाधारणं कारणं करणं व्यापारश्च तज्जन्यत्वे सति तज्जन्यजनकः यथा घटं प्रति दण्डः करणं भ्रमिक्रिया च व्यापारः दण्डजन्यत्वे सति दण्डजन्यघटजनकत्वात् भ्रमिक्रियायां व्यापारलक्षणं समन्वेति भ्रमिरूपव्यापारजनकत्वात् घटस्य असाधारणकारणत्वाच्च दण्डः करणं भवति तथैव प्रत्यक्षे इन्द्रियं करणं सन्निकर्षः व्यापारः सन्निकर्षस्य च इन्द्रियजन्यत्वात् इन्द्रियजन्यप्रत्यक्षजनकत्वाच्च अनुमितौ परामर्शः व्यापारः व्याप्तिज्ञानजन्यत्वे सति व्याप्तिज्ञानजन्य अनुमितिजनकत्वात् व्याप्तिज्ञानं करणं भवति एवमेव उपमितौ अतिदेशवाक्यार्थस्मरणं व्यापारः सादृश्यज्ञानं करणं शाब्दबोधे पदजन्यपदार्थोपस्थितिः व्यापारः पदज्ञानं करणं भवति एषा व्यापारस्य प्रक्रिया अस्माभिः अधस्तनेन रेखाचित्रेण ज्ञातुं शक्यते अथवा करणत्वाघटितं प्रत्यक्षस्य लक्षणान्तरमपि शास्त्रेषु प्रतिपादितं विद्यते तथा हि यत्किञ्चित् प्रत्यक्षव्यक्तिमादाय तद्व्यक्तिवृत्ति अनुमिति अवृत्ति जातिमत्त्वं प्रत्यक्षस्य लक्षणं भवति तथा हि अयं घटः इत्याकारकप्रत्यक्षवृत्तिः एवम् अनुमृत्यवृत्तिजातिः प्रत्यक्षत्वजातिः तादृशजातिमत्त्वं प्रत्यक्षसामान्ये वर्तते इति कृत्वा सर्वेषु प्रत्यक्षेषु नित्यानित्यसाधारणेषु लक्षणसमन्वयः अत्र लक्षणे अनुमित्यवृत्तित्वम् इत्यनुक्तौ प्रत्यक्षव्यक्तिवृत्तिजातिपदेन अनुभवत्वगुणत्वादिजातिमादाय अनुमित्यादौ अतिव्याप्तिः भवति अत्र प्रसङ्गात् अनुमितिलक्षणम् अपि विचार्यते परामर्शजन्यं ज्ञानम् अनुमितिः परामर्शजन्यत्वे सति ज्ञानत्वम् अनुमितेः लक्षणं पर्वतो वह्निमान् इत्याकारक अनुमितौ वह्निव्याप्यधूमवान् पर्वतः इत्याकारकपरामर्शजन्यत्वस्य ज्ञानत्वस्य च विद्यमानत्वेन लक्षणसमन्वयः अत्र लक्षणे ज्ञानत्वमात्रोक्तौ प्रत्यक्षादौ अतिव्याप्तिः स्वध्वंसं प्रति परामर्शस्य प्रतियोगिविधेया कारणत्वात् परामर्शजन्यत्वमात्रोक्तौ परामर्शध्वंसे अतिव्याप्तिः भविष्यति अतः ज्ञानत्वमपि उक्तं परामर्शस्तावत् व्याप्तिप्रकारकपक्षधर्मता ज्ञानं वह्निव्याप्यो धूमः इति व्याप्तिप्रकारकं ज्ञानं यतोहि व्याप्यो नाम व्याप्तेः आश्रयः तथा च साध्यव्याप्तिविशिष्टो हेतुः इति ज्ञाने व्याप्तिः प्रकारो भवति धूमवान् पर्वतः इति पक्षधर्मता ज्ञानं तथा च वह्निव्याप्य धूमवान् पर्वतः इति ज्ञानं परामर्शः ननु परामर्शविषयक अनुव्यवसाये परामर्शजन्यत्वस्य ज्ञानत्वस्य च विद्यमानत्वेन अतिव्याप्तिः ज्ञानविषयकं ज्ञानम् अनुव्यवसायः इति कथ्यते अनुव्यवसायः मानसप्रत्यक्षात्मकः भवति यथा अयं घटः इति प्रत्यक्षानन्तरम् अयं घटः इत्याकारकज्ञानवान् अहम् इत्याकारकः अनुव्यवसायः भवति अनुव्यवसायं प्रति व्यवसायज्ञानं कारणं भवति तथा च वह्निव्याप्यधूमवान् पर्वतः इति परामर्शानन्तरं जायमाने वह्निव्याप्यधूमवान् पर्वतः इत्याकारकज्ञानवान् अहम् इत्याकारके अनुव्यवसाये
परावर्षजन्यत्वं वर्तते एव। तथा च उक्तातिव्याप्तिवारणाय अनुमितिलक्षणे हेत्वविषयकत्वम् अपि वक्तव्यम्। इत्थञ्च हेत्वविषयकत्वे सति परामर्शजन्यत्वे सति ज्ञानत्वम् अनुमितेः लक्षणम् इति फलितम्। अनुमितिः पक्षविषयिणी साध्यविषयिणी च भवति, किन्तु हेतुविषयिणी न भवति। अतः अनुमितौ हेत्वविषयकत्वस्य विद्यमानतया लक्षणसमन्वयः भवति। परामर्शः च सर्वदा हेतुविषयकः भवति, अतः परामर्शानुव्यवसायोऽपि हेतुविषयक एव भवति। यतोहि व्यवसाये ये विषयाः भवन्ति ते सर्वेपि अनुव्यवसायस्यापि विषयाः भवन्ति। तथा च परामर्शानुव्यवसाये हेतुविषयकत्वस्यैव विद्यमानत्वेन हेत्वविषयकत्वविरहेण न अतिव्याप्तिः। ननु तथापि कदाचित् धूममान् पर्वतो वह्निमान् इति हेतुविषयिणी अपि अनुमितिः अनुभवसिद्धा। तथाविद हेतुविषयकानिमितौ उक्तलक्षण अगमनात् अव्याप्तिः इति चेत् न। हेत्वविषयकपरामर्शजन्यज्ञानवृत्ति अनुभवत्वव्याप्यजातिमत्त्वम् इति विवक्षणात् उक्तदोषवारणात्। तथा च हेत्वविषयकपरामर्शजन्यं ज्ञानं हेतु अविषयिणी अनुमितिः, तद्वृत्तिः अनुभवत्वव्याप्यजातिः अनुमितित्वजातिः, तादृशजातिमत्त्वम् अनुमितिसामान्ये वर्तते इति कृत्वा लक्षणसमन्वयः भवति। अत्रैव प्रसङ्गात् अनुमितेः लक्षणान्तरमपि उक्तं, व्याप्तिज्ञानकरणं यत्र वर्तते तद्ज्ञानम् अनुमितिः, तथा च व्याप्तिज्ञानकरणकं ज्ञानम् अनुमितिः। अनुमितौ व्याप्तिज्ञानं करणं वर्तते इति पूर्वमेव प्रतिपादितम्। अतः व्याप्तिज्ञानकरणकत्वस्य ज्ञानत्वस्य च अनुमितौ विद्यमानत्वेन लक्षणसमन्वयः भवति। अत्र प्रसङ्गात् व्याप्तेः स्वरूपमपि किञ्चित् ज्ञातव्यम्। साहचर्यनियमो व्याप्तिः। साहचर्यं नाम समानाधिकरण्यं, समानम् एकम् अधिकरणं ययोः तौ समानाधिकरणौ, तयोः भावः समानाधिकरण्यम् इति व्युत्पत्त्या समानाधिकरण्यं नाम एकाधिकरणवृत्तित्वम्। यथा धूमः वह्निश्च एकस्मिन् अधिकरणे पर्वते महानसे वा स्तः, तेन धूमसमानाधिकरणा वह्निः, वह्निसमानाधिकरणश्च धूमः वर्तते। अतेव धूमसामानाधिकरण्यं वह्नौ वर्तते, वह्निसामानाधिकरण्यञ्च धूमे वर्तते। किन्तु सामानाधिकरण्यनियमस्तु धूमे एव वर्तते, न तु वह्नौ। यतोहि धूमस्य यावदधिकरणेषु वह्निरस्ति, यत्र यत्र धूमः तत्र तत्र वह्निः इति। किन्तु वह्नेः यावदधिकरणेषु धूमः नास्ति, तप्त अयोगोलके वह्निसत्त्वेऽपि धूमाभावात्, तस्मात् यत्र यत्र वह्निः तत्र तत्र धूमः इति नियमः नास्ति। एतेन ज्ञायते यत् धूमः सर्वदैव वह्निसमानाधिकरणः वर्तते, वह्निस्तु कुत्रचित् पर्वदादौ एव धूमसमानाधिकरणः अस्ति, कुत्रचित् अयोगोलकादौ तु धूमसमानाधिकरणः नास्ति। अतः सामानाधिकरण्यनियमः धूमे एव वर्तते, सामानाधिकरण्यनियमः एव व्याप्तिः इति धूमे व्याप्तिः विद्यते। व्याप्तिः यत्र विद्यते सः व्याप्यः इति कथ्यते, अतः धूमः व्याप्यः भवति। धूमः कस्य व्याप्यः इति जिज्ञासायाम् उच्यते वह्नेः व्याप्यः इति। अतः वह्निः धूमस्य व्यापकः भवति, यतोहि यस्य व्याप्यः सः एव व्यापकः। एतादृश्याः व्याप्तेः ज्ञानमेव अनुमितिं प्रति करणं भवति। व्याप्तिश्च अन्वयव्यतिरेकिभेदेन द्विधा भवति। साहचर्यभेदेन व्याप्तौ भेदः, यत्र यत्र हेतुः तत्र तत्र साध्यमिति साध्यहेत्वोः सहचारः
अन्वय सहचारः। यत्र यत्र साध्याभावः तत्र तत्र हेत्वभावः इति साध्याभाव हेत्वभावयोः सहचारः व्यतिरेक सहचारः इति कथ्यते। अन्वय सहचारेण या व्याप्तिः गृह्यते सा अन्वयव्याप्तिः इति कथ्यते, तथैव व्यतिरेक सहचारेण या व्याप्तिः गृह्यते सा व्यतिरेकव्याप्तिः इति कथ्यते। अन्वयव्याप्तिः इदानीं विविच्यते। अन्वयव्याप्तिरपि पूर्वपक्षसिद्धान्तभेदेन द्विधा वर्तते। पूर्वपक्षव्याप्तेः स्वरूपं साध्याभाववदवृत्तित्वमिति। सिद्धान्तव्याप्तेः स्वरूपं हेतुव्यापकसाध्यसामानाधिकरण्यमिति। साध्याभाववत् इत्यत्र मदुवर्थः अधिकरणत्वम्, अवृत्तित्वञ्च वृत्तित्वाभावः, तथा च साध्याभावाधिकरणनिरूपितवृत्तित्वाभावो व्याप्तिः इति निष्पन्नम्। लक्षणसमन्वयप्रकारश्च इत्थं वर्तते। पर्वतो वह्निमान् धूमात् इति सद्धेतुकस्थले साध्यो वह्निः, साध्याभावः वह्न्यभावः, तदधिकरणं जलहृदः, तन्निरूपितवृत्तिता मीनशैवालादौ, वृत्तित्वाभावः धूमे इति लक्षणसमन्वयः। धूमवान् वह्नेः इति असद्धेतुकस्थले साध्यो धूमः, साध्याभावः धूमाभावः, तदधिकरणम् अयोगोलकं, तन्निरूपितवृत्तितैव वह्नौ वर्तते, वृत्तित्वाभावस्य अवर्तमानत्वात् न अतिव्याप्तिः। इदं द्वयमपि अधोलिखितरेखाचित्राभ्यां दातुं शक्यते। प्रथमचित्रे वन्यभावस्य साध्याभावस्य अधिकरणं जलहृदः, तद्वृत्तित्वं मीनादौ अस्ति, वृत्तित्वाभावः धूमे गच्छति इति व्याप्तेः गमनेन धूमे लक्षणसमन्वयः भवति। द्वितीयचित्रे तावत् साध्यस्य अभावः धूमाभावः, तस्य अधिकरणम् अयोगोलकं वर्तते, तन्निरूपितवृत्तित्वमेव वह्नौ अस्ति, वृत्तित्वाभावः वह्नौ नास्ति इति कृत्वा तत्र लक्षणसमन्वयः न भवति इति नातिव्याप्तिः। उपर्युक्तायाः व्याप्तेः ज्ञानम् एव अनुमितिं प्रति करणं भवति। यतोहि उक्तं व्यापारस्तु परामर्शः करणं व्याप्तिधीर्भवेत् अनुमायाम्। अनुमायां नाम अनुमितौ किं करणम् इति जिज्ञासायां व्याप्तिधीः अर्थात् व्याप्तिज्ञानं निरुक्तायाः व्याप्तेः ज्ञानमेव अनुमितिं प्रति करणं। यथा पूर्वमेव उक्तं करणं सव्यापारकं भवति, व्यापारद्वारा यत् कार्यं जनयति तदेव करणं भवति। तादृश अनुमितौ व्याप्तिज्ञानेन जननीयायां कः व्यापारः इति जिज्ञासायां कारिकावलीकृता उक्तं व्यापारस्तु परामर्शः। व्यापारो नाम तज्जन्यत्वे सति तज्जन्यजनकत्वम् इति अस्माभिः पूर्वमेव उक्तं। परामर्शः व्याप्तिज्ञानेन जन्यते। यतोहि परामर्शः कः इति जिज्ञासायां पूर्वं प्रतिपादितं व्याप्तिविशिष्टपक्षधर्मताज्ञानं परामर्शः। विशिष्टबुद्धिः इयं, विशिष्टबुद्धौ विशेषणज्ञानं कारणं भवति। परामर्शे पक्षे हेतुः विशेषणं, हेतौ व्याप्तिः विशेषणम्। अतः व्याप्तेः यावज्ञानं न भवति तावत्पर्यन्तं व्याप्तिविशिष्टहेतुमान् पक्षः इति परामर्शात्मकं ज्ञानमपि न जन्यते। तस्मात् परामर्शज्ञानं प्रति व्याप्तिज्ञानं कारणं भवति, तथा च व्याप्तिज्ञानजन्यत्वं परामर्शे आगतम्। एवमेव व्याप्तिज्ञानेन जन्याया अनुमितिः, तादृश अनुमितिं प्रत्यपि परामर्शस्य व्यापाररूपेण कारणत्वात् तज्जन्यजनकत्वमपि आगतं, तथा च परामर्शः व्यापारः भवति। एवं हि परामर्शात्मकव्यापारद्वारा अनुमितिं प्रति व्याप्तिज्ञानं
करणं भवति इति व्याप्तिज्ञानम् अनुमानं प्रमाणम् इत्युच्यते। नमस्कारः।